गुरुपादुका पंचकं जगज्जनिस्तेमलयाय याभ्याम् अगण्यपुण्योदय भाविताभ्यां त्रयी शिरोजात निवेदिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां विपत्तमस्तोम विकर्तनाभ्यां विशिष्टसम्पत्ति विवर्तनाभ्यां नमञ्जनाशेष विशेषदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां समस्तदुस्तर्ककलङ्ग पंकापनोदन प्रौढ़ जलाशयाभ्यां निराश्रयाभ्यां निखिलाश्रयाभ्यां नमो नमः श्री गुरुपादुकाभ्यां तापत्रयादित्यकरादितानां छायामयीभ्याम् अतिशीतलाभ्याम् आपन्नसंरक्षणदक्षिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां यतो गिरो प्राप्य धिया समस्ता नियानिवृत्ताः सममेव नित्याः ताभ्यामजेषाच्युतभाविताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां ये पादुका मादरेण पठन्ति नित्यः प्रयताः प्रभाते तेषां गृहे नित्यनिवासशीला श्रीदेशिकेन्द्रस्य कटाक्षलक्ष्मीः इति श्रीगुरुपादुका पञ्चकं सम्पूर्णम्।